हरि ओम। सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रवाद् समीवं विश्वदो भृत्वा अद्य तिष्ठद्दशाङ्गुलं पुरुष एवेद्य सर्वं यद्भूतं यश्च भव्यम् उदां हृदद्वक्षेयनानः यदन्नेनातिरोहति एतावानस्य महिमा अदोज्जायायश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवीं त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्य वान् भवान् पुनः ततो विश्वं विक्रामत् शासनानशसने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अद्यरिष्यत्यद पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमजन्वद वसन्तो अस्यासीदाज्यं ग्रीष्मच्चरत्तविः शब्दास्यासन् परिदयः त्रिसप्तत्समिदकृदाः देवाय यज्ञं दन्मानाः अबत्तन् पुरुषं पशुं तं यज्ञं परिहिषि प्रौशन् पुरुषं जातमक्रदः तेन एव अयजन्त सात्याऋषयश्च ये तस्माद् यज्ञात् सर्वहुदः ऋषस्सामानि जगृणे सन्दासि जगृणे तस्माद् यजुस्तस्मान्न जायत तस्मात्स्वा अजायन्त एके सोऽभवयाददः कावोह जगृणे तस्माद् तस्माजाद अजावयः यत्पुरुषं व्यक्तद् कथिता हिव कल्पयन् मुखं किमस्य हौ बाहु काऊरुपादा उच्चेददे ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यत्कृतः ऊरुतदस्यद्वैश्यः पद्यो शूद्रोजायत चन्द्रमा मनसो जातः सहोसूर्योजायत मुखातिकृच्छात् निक्षत्प्राणाद्वायुरजायत नात्या आसितन्दरिशं शीष्णोत्यौ समवर्तत पद्भ्यां भूमिमतो पुरोदात् तथा लोक अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमुसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन्यदास्ति दादा पुरस्ताद्मुदाज्जहार चक्रवप्रविद्मान् परिचक्रचक्रारि तमेवं विद्याहमृदयः भवति नान्यः बन्धा अयनान विद्यते यज्ञेन यज्ञमयञ्जन्त देवाः तानि धर्माणि प्रथमाम्यासन् देहनागं महिमासन्ते यत्र पूर्वे सात्यासन्ति देवाः अप्त्यः सम्भूतः पृथिव्यैरसाश्च विश्वकर्मण समवर्तदादि तस्या त्वष्टा विततत् रूपमेरि तत्पुरुषविश्वमाञ्जानमक्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्याहृदयः भवति नान्यः बन्धा विद्येयनानः प्रजापति सरिति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीना पदमिच्छन्ति वेदसः यो देवेभ्यो यो देवानां पुरोहितः देवेभ्यो जातः रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तत देव अक्रे ततप्रवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीशत्ये लक्ष्मीष्टपतन्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम्। अश्विनौ व्याप्तं युष्टं मनीषाणान् अमं मनीषाणान् सर्वं मनीषाणान्।